ॐ ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंधारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं दशमस्कन्धः षष्ठोऽध्याय पूतना उद्धार। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीशुक उवाच नन्दः पथिबतः सौरैर्मृषेति विचिन्तयन् नन्दः पथिबतः सौरैर्न मृषेति विचिन्तयन् हरिं जगाम शरणम् उत्पाता गणसंकिता। कंसेन प्रहिता घोरा पूतना बालघातिनी शिशुंश्च चारनिघ्नन्ति पुरग्राम व्रजादिषु। न यत्र श्रवणादीनि रक्षोज्ञानी स्वकर्मसु कुर्वन्ति सात्वतां भर्तृर्जातु धान्यस्ततत्त्रयी। जाखेचर्ये कदोपेक्ष्य पूतनानन्दगोकुलं जोषित्वा मायायात्मानं प्राविशत् कामचारिणी। तां केशबन्धव्यतिशक्तमल्लिका बृहन्नितम्ब स्तनकृच्छ्रमध्यमां सुवाससं कम्पितकर्णभूषण तुय्यल्लसत्कुन्तलमण्डिताननाम्। बल्गुस्मितापाङ्गविसर्गवीक्षितैः मनोहरन्तीं वनितां व्रजौकसाम् अमं सतां भोजकरेण रूपिणीं गोप्यः श्रियः द्रष्टुं विवागतां पतिम्। बालग्रह तत्र विचिन्वति शिशुं जदृच्छया नन्दगृहे सदन्तकं बालं प्रतिच्छन्न निजोरुचे तेजसं ददर्श तल्पेऽग्निं
इवाहितं वसि विबुध्यतां बालकुमारिकाग्रहं चराचरात्मा असनिगृह्यते क्षणः अनन्तमारोपयदन्तपयोदङ्कमन्तकं जठोरगं सुप्तं बुद्धिरज्जुदे तां तीक्ष्णचित्तामतिं वामचेष्टितां भिक्षान्तरां कोशपरिच्छदाशिवत् वरस्त्रियं तत्प्रभया च दर्शिते निरीक्ष्यमाणो जननीयतिष्ठताम् तस्मिन् स्तनं दुर्जरवीर्यमुल्बणं घोराङ्कमादाय शिशोर्ददावत गाढं कराभ्यां भगवान् प्रपीड्यत प्राणैः समं रोष समन्वितोऽपि वत् सा मुञ्चाळमिति प्रभासुनी निष्पीड्यमाना खिलजीवमर्मणि बिवृत्य नेत्रे चरणौ भुजौ मुहुः प्रस्वीनगात्रा क्षिपतया रुरोधः तस्यास्वनेनाति गभीररंसा साद्रीर्महीद्योश्च चचालसग्रह रसादिशश्च प्रतिनिधिरे जनः पेतुः कितौ वज्र निपातशङ्कया निशाचरित्थं व्यथितस्तनादसूर्व्याधाय केशां चरणौ भुजावपि प्रसार्य गोष्ठे निजरूपमस्थिता वज्राहतो वृत्र इवापतन्नृप पतमानोऽपि तद्देह स्त्रीवच्युतन्तरद्रुमान् चूर्णयामास राजेन्द्र महादासित्वमद्भुतम् ईशामात्रो ग्रहदृष्टांस्यं गिरिकन्दरनासिकं गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमुर्धरम् अन्धकूपगभीराख्यं कुलिनारोहभीषणं बद्धसेतु भुजोर्वङ्घ्री शून्योदयो रथोद्धरम् सन्तत्रशुष्म तद्विक्य गोपागोप्यः कळेवरं कुर्वन्तु तन्निः सहस्वनीत भिन्नहृत्कर्णमस्तकः बालं च तस्याउरसी क्रीडन्तम् अकुतो भयं गोप्यस्तूर्णं समभेत्य जगृहुर्जातसम्भ्रमा जशोदारोहिणीभ्यां ताः समं बालस्य सर्वतः रक्षां विदधिरे सम्यक् गोपुच्छ भ्रमणादिभिः गोमूत्रेण स्नापयित्वा पुनर्गोरसार्वकं रक्षां चकृष्टसकृता द्वादशाङ्गेषु नामभिः गोप्य संस्पृष्टशरीरा अङ्गेषु करयोः पृथक् न्यस्यात्मन्यथ बालस्य बीजन्यासमकुर्वत अव्याजोङ्घ्रीमणिमां स्तवदान्नचोरु जज्ञोच्युतः कटितटं जठरां हयास्य हृत्केशवस्त्वदुरैष विनस्तु कण्ठं विष्णुर्भुजं मुखं गुरुक्रमैश्वरः कम् अग्र्यग्रत्य सहगतो हरिरस्तु पश्चात् त्वत्पार्श्वयोर्धनुरसि मधुभाजनश्च कोणेषु शङ्ख उरुगाय उपर्युपेन्द्र स्तार्क्ष्यः हितौ हलधर पुरुषः समन्तात् इन्द्रियाणि हृषिकेश प्राणान्नारायणोऽवतु श्वेतद्वीपपतिस्तच्चित्तं मनोजोगेश्वरोऽवतु कृष्णे गर्भस्तु ते बुद्धिम् आत्मानं भगवान् परः क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः व्रजन्तम् अव्याद्वैकुण्ठ आसीनं त्वां श्रियः पति भुञ्जानं यज्ञभुक् पातु सर्वग्रहभयङ्करः डाकिन्यो जातु धान्यश्च कुष्माण्डाजेर्भकग्रह भूतप्रेत पिशाचाश्च यक्षरक्षो विनायकः
कोटरा रेवती ज्येष्ठा पूतना मातृकादय उन्मादाजे व्यपस्मारा देह प्राणेन्द्रिय द्रुह स्वप्न दृष्टा महोत्पाता वृद्धबालग्रास्तदे सर्वे नश्यन्तु ते विष्णोर्नाम ग्रहणभिरव। श्रीशुक उवाच इति प्रणयबद्धाभिर्गोपीभिः कृतरक्षणं पापपाययित्वा स्तनं माता सन्देशवेशदात्मजम् तावन्नन्दादयो गोपा मथुराया व्रजं गतः विलोक्य पुतना देहं बहुवरिति विस्मिता नूनं बतर्षि सञ्जातो योगेशो वा समासत सो एव दृष्टो व्युत्पातो जदाहार करुन्दिवि कलेवरं परशुभिस्थित्वा तत्ते व्रजौकस दूरे क्षिप्त्वा वयवसो यदहन् काष्ठधिष्ठितम् दह्यमानस्य देहस्य धूमश्च गुरुसौरभ उत्थितः कृष्णनिर्भुक्त सपद्या हतपाप्नः पूतना लोकबालाग्नि राक्षसी रुधिरासना जिगांसयापि हरये स्तनं दत्त्वा पशद्गतिम् किं पुनः श्रद्धया भक्ता कृष्णाय परमात्मने यच्छन् प्रियतमं किं नु रक्तास्तन्मातरो यथा पद्भ्यां भक्तहृदिस्थाभ्यां बन्धाभ्यां लोकवन्दितै अङ्गं यस्याः समाक्रम्य भगवान् पिबत्स्तनम् जातु धान्योऽपि सा स्वर्गम् अवाप जननी गतिं कृष्णभुक्तस्तनक्षीरः किमु गावो न मातरः पयांसि जासामपि वत् पुत्रस्नेहसुतान्युळम् भगवान् देवकी पुत्रः कैवल्यार्जक्रीडप्रदा तासामविरतं कृष्णे कुर्वतीनां सुते क्षणं न पुनः कल्पते राजन् संसारो ज्ञानसम्भवः कटधूमस्य सौरभ्यम् अवग्राह्य व्रजौकस किमिदं कुत एवेति वदन्तो व्रजमायुः ते तत्र वर्णितं गोपैः पूतनां गमनादिकं श्रुत्वा तन्निधनं स्वस्ति शिशोश्चासन् सुविस्मिता नन्दः सपुत्रमादाय प्रत्यागतमुदारधि मद्युपाघ्राय परमां मुदं लेभे कुरुद्वा जयेत्पुतनामोक्तं कृष्णस्यार्भकमद्भुतं शृणुयात् श्रद्धया मर्त्यो गोविन्दे लभते रतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षष्ठोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।